श्री राधा कृष्ण अष्टक स्तोत्रम्। श्री गणेशाय नमः। ॐ राधा कृष्णं सदा वन्दे वृन्दावन विहारिणं मधुरता सुधा सिन्धुं दीनबन्धुदयाकरं। सौरीकुलकुञ्जेषु बिर्हन्तं हृदा भजे बकुलकन्दलीकुञ्जे राधाकृष्णविराजितं। सखीवृन्दे मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दे सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकेदेयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रे समाराध्यं गीयमानं सुधीजने राधाकृष्णं प्रभाते च प्रणमामि कृपासपदम्। सुभगं राधिका कृष्णं किशोरवयसयुक्तम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तेषु भावनालभ्यं गुणज्ञपरिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माग्निभक्तिसम्प्रदं राधा सर्वे राधेन शरणान्ते निमित्तम्। इति श्री राधाकृष्ण अष्टकं स्तोत्रं सम्पूर्णम्। श्री राधाकृष्ण अष्टक स्तोत्रम्। श्री गणेशाय नमः। ॐ राधा कृष्णं सदा वन्दे वृन्दावन विहारिणं मधुरता सुधा सिन्धुं दीनबन्धुदयाकरं। सौरीकुलकुञ्जेषु बिर्हन्तं हृदा भजे बकुलकन्दलीकुञ्जे राधाकृष्णविराजितं। सखीवृन्दे मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दे सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकेदेयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रे समाराध्यं गीयमानं सुधीजने राधाकृष्णं प्रभाते च प्रणमामि कृपासपदम्। सुभगं राधिका कृष्णं किशोरवयसयुक्तम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तेषु भावनालभ्यं गुणज्ञपरिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माग्निभक्तिसम्प्रदं राधा सर्वे राधेन शरणान्ते निमित्तम्। इति श्री राधाकृष्ण अष्टकं स्तोत्रं सम्पूर्णम्। श्री राधाकृष्ण अष्टक स्तोत्रम्। श्री गणेशाय नमः। ॐ राधा कृष्णं सदा वन्दे वृन्दावन विहारिणं मधुरता सुधा सिन्धुं दीनबन्धुदयाकरं। सौरीकुलकुञ्जेषु बिर्हन्तं हृदा भजे बकुलकन्दलीकुञ्जे राधाकृष्णविराजितं। सखीवृन्दे मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दे सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकेदयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रे समाराध्यं गीयमानं सुधीजने राधाकृष्णप्रभाते च प्रणमामि कृपासपदम्। सुभगं राधिका कृष्णं किशोरवयसयुक्तम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तेषु भावनालभ्यं गुणज्ञपरिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माग्रिभक्तिसम्प्रदं राधा सर्वे राधेन शरणान्ते निमित्तम्। इति श्री राधाकृष्णाष्टकं स्तोत्रं सम्पूर्णम्। श्री राधाकृष्णाष्टक स्तोत्रम्। श्री गणेशाय नमः। ॐ राधाकृष्णं सदा वन्दे वृन्दावन विहारिणं मधुरता सुधा सिन्धुं दीनबन्धुदयाकरं। सोरीकुलकुञ्जेषु बिर्हन्तं हृदा भजे बकुलकन्दलीकुञ्जे राधाकृष्णविराजितं। सखीवृन्दे मुदाराध्यं पुष्पमाला सुशोभितं सम्रामि राधिका कृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दे सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकेदयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रे समाराध्यं गीयमानं सुधीजने राधाकृष्णप्रभाते च प्रणमामि कृपासपदम्। सुभगं राधिका कृष्णं किशोरवयसयुक्तम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तेषु भावनालभ्यं गुणज्ञपरिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माग्रिभक्तिसम्प्रदं राधा सर्वे राधेन शरणान्ते निमित्तम्। इति श्री राधाकृष्णाष्टकं स्तोत्रं सम्पूर्णम्। श्री राधाकृष्णाष्टक स्तोत्रम्। श्री गणेशाय नमः। ॐ राधाकृष्णं सदा वन्दे वृन्दावन विहारिणं मधुरता सुधा सिन्धुं दीनबन्धुदयाकरम्। सोरीकुलकुञ्जेषु बिर्हन्तं हृदा भजे बकुलकन्दलीकुञ्जे राधाकृष्णविराजितं। सखीवृन्दे मुदाराध्यं पुष्पमाला सुशोभितं सम्रामि राधिका कृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दे सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकेदयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रे समाराध्यं गीयमानं सुधीजने राधाकृष्णप्रभाते च प्रणमामि कृपासपदम्। सुभगं राधिका कृष्णं किशोरवयसयुक्तम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तेषु भावनालभ्यं गुणज्ञपरिकीर्तितं। राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माग्रिभक्तिसम्प्रदं राधा सर्वे राधेन शरणान्ते निमित्तम्। इति श्री राधाकृष्ण अष्टकं स्तोत्रं सम्पूर्णम्। श्री राधाकृष्ण अष्टक स्तोत्रम्। श्री गणेशाय नमः। ॐ राधाकृष्णं सदा वन्दे वृन्दावन विहारिणं मधुरता सुधासिन्धुं दीनबन्धुदयाकरं। सौरीकुलकुञ्जेषु बिर्हन्तं हृदा भजे बकुलकन्दलीकुञ्जे राधाकृष्णविराजितम्। सखीवृन्दे मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दे सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकेदेयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रे समाराध्यं गीयमानं सुधीजने राधाकृष्णं प्रभाते च प्रणमामि कृपासपदम्। सुभगं राधिका कृष्णं किशोरवयसयुक्तम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तेषु भावनालभ्यं गुणज्ञपरिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माग्रिभक्तिसम्प्रदं राधा सर्वे राधेन शरणान्ते निमित्तम्। इति श्री राधाकृष्ण अष्टकं स्तोत्रं सम्पूर्णम्। श्री राधाकृष्ण अष्टक स्तोत्रम्। श्री गणेशाय नमः। ॐ राधाकृष्णं सदा वन्दे वृन्दावन विहारिणं मधुरता सुधासिन्धुं दीनबन्धुदयाकरं। सौरीकुलकुञ्जेषु बिर्हन्तं हृदा भजे बकुलकन्दलीकुञ्जे राधाकृष्णविराजितम्। सखीवृन्दे मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दे सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकेदेयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रे समाराध्यं गीयमानं सुधीजने राधाकृष्णं प्रभाते च प्रणमामि कृपासपदम्। सुभगं राधिका कृष्णं किशोरवयसयुक्तम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तेषु भावनालभ्यं गुणज्ञपरिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माग्रिभक्तिसम्प्रदं राधा सर्वे राधेन शरणान्ते निमित्तम्। इति श्री राधाकृष्ण अष्टकं स्तोत्रं सम्पूर्णम्। श्री राधाकृष्ण अष्टक स्तोत्रम्। श्री गणेशाय नमः। ॐ राधाकृष्णं सदा वन्दे वृन्दावन विहारिणं मधुरता सुधासिन्धुं दीनबन्धुदयाकरं। सौरीकुलकुञ्जेषु बिर्हन्तं हृदा भजे बकुलकन्दलीकुञ्जे राधाकृष्णविराजितम्। सखीवृन्दे मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दे सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिके देयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रे समाराध्यं गीयमानं सुधीजने राधाकृष्णं प्रभाते च प्रणमामि कृपासपदम्। सुभगं राधिका कृष्णं किशोरवयसयुक्तम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तेषु भावनालभ्यं गुणज्ञपरिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माग्निभक्तिसम्प्रदं राधा सर्वे राधेन शरणान्ते निमित्तम्। इति श्री राधाकृष्ण अष्टकं स्तोत्रं सम्पूर्णम्। श्री राधाकृष्ण अष्टक स्तोत्रम्। श्री गणेशाय नमः। ॐ राधाकृष्णं सदा वन्दे वृन्दावन विहारिणं मधुरता सुधा सिन्धुं दीनबन्धुदयाकरं। सोरीकुलकुञ्जेषु बिर्हन्तं हृदा भजे बकुलकन्दलीकुञ्जे राधाकृष्णविराजितम्। सखीवृन्दे मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दे सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिके देयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रे समाराध्यं गीयमानं सुधीजने राधाकृष्णं प्रभाते च प्रणमामि कृपासपदम्। सुभगं राधिका कृष्णं किशोरवयसयुक्तम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तेषु भावनालभ्यं गुणज्ञपरिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माग्निभक्तिसम्प्रदं राधा सर्वे राधेन शरणान्ते निमित्तम्। इति श्री राधाकृष्ण अष्टकं स्तोत्रं सम्पूर्णम्। श्री राधाकृष्ण अष्टक स्तोत्रम्। श्री गणेशाय नमः। ॐ राधाकृष्णं सदा वन्दे वृन्दावन विहारिणं मधुरता सुधा सिन्धुं दीनबन्धुदयाकरं। सोरीकुलकुञ्जेषु बिर्हन्तं हृदा भजे बकुलकन्दलीकुञ्जे राधाकृष्णविराजितम्। सखीवृन्दे मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दे सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिके देयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रे समाराध्यं गीयमानं सुधीजने राधाकृष्णं प्रभाते च प्रणमामि कृपासपदम्। सुभगं राधिका कृष्णं किशोरवयसयुक्तम्। असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तेषु भावनालभ्यं गुणज्ञपरिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माग्रिभक्तिसम्प्रदं राधा सर्वे राधेन शरणान्ते निमित्तम्। इति श्री राधाकृष्ण अष्टकं स्तोत्रं सम्पूर्णम्। श्री राधाकृष्ण अष्टक स्तोत्रम्। श्री गणेशाय नमः। ॐ राधाकृष्णं सदा वन्दे वृन्दावन विहारिणं मधुरता सुधा सिन्धुं दीनबन्धुदयाकरं। सोरीकुलकुञ्जेषु बिर्हन्तं हृदा भजे बकुलकन्दलीकुञ्जे राधाकृष्णविराजितं। सखीवृन्दे मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दे सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकेदेयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रे समाराध्यं गीयमानं सुधीजने राधाकृष्ण प्रभाते च प्रणमामि कृपासपदम्। सुभगं राधिका कृष्णं किशोरवयसयुक्तम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तेषु भावनालभ्यं गुणज्ञपरिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माग्रिभक्तिसम्प्रदं राधा सर्वे राधेन शरणान्ते निमित्तम्। इति श्री राधाकृष्ण अष्टकं स्तोत्रं सम्पूर्णम्।